व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्वाम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य प्रथमपादस्य विचारः चलति। अद्य एकः पूर्वपरयोः इति सूत्रविषये विचारः प्रवर्तते। यथा भवन्तः सर्वे जानन्ति एव, एतत् सूत्रम् अधिकारसूत्रं वर्तते। अधिकारोऽयम् इति काशिकाकारः लिखति। एतस्य सूत्रस्य अधिकारः तावत् कस्मात् सूत्रात् प्राक् अथवा किं सूत्रम् अभिव्याप्य वर्तते इत्यस्य विचारः करणीयः। तत्र काशिकाकारः वदति, ख्यात्यात् परस्य इति प्राग् एतस्मात् सूत्रात् इतः उत्तरं यद् वक्ष्यामः तत्र पूर्वस्य परस्य द्वयोरपि स्थाने एकादेशः भवति इति इत्येतद् वेदितव्यम्। अर्थात् ख्यात्यात् परस्य इति प्राक् एतस्मात् सूत्रात् इतः उत्तरम्, अर्थात् एकः पूर्वपरयोः इति सूत्रात् उत्तरं यत् सूत्रं यत् किमपि वर्तते तत्र यद् वक्ष्यामः, अर्थात् यः आदेशः भवति तत्सूत्रैः तत्र पूर्वस्य परस्य द्वयोरपि स्थाने एकादेशः स भवति इति ज्ञातव्यम्। यदा अग्रे सूत्रं तत्र उपदिष्टं भवति, आद्गुणः इति वर्तते। तत्र अचि पूर्वस्य अवर्णात् परस्य स्थाने एकः गुणः भवति, यथा खट्वेन्द्रः, मालेन्द्रः। अत्र अच् भवति इन्द्रघटकः इकारः उभयत्र, खट्वा इन्द्रः, माला इन्द्रः। ततः पूर्वं तत्र अवर्णः वर्तते, खट्वा घटकः, वकार घटकः, अकार, माला घटकः, आकारः। उभयोः स्थाने अत्र गुण एकादेशः भवति। अत्र काशिकाकारः कथयति, पूर्वपरग्रहणं द्वयोरपि युगपत् आदेश प्रतिपत्त्यर्थम्। अत्र एकः पूर्वपरयोः इति सूत्रे यत् पूर्वपरयोः ग्रहणम् अत्र कृतं वर्तते तस्य मुख्यं प्रयोजनं वर्तते एककालावच्छेदेनैव उभयोः स्थाने आदेशस्य प्रतिपत्तिर्यथा स्यात्। एतदर्थम् अत्र पूर्वपरयोः इत्यस्य कथनं वर्तते। एकस्यैव हि स्यात् नोभे सप्तमी पंचम युगत प्रकल्पिके भवतः इति। अत्र एकस्यैव स्यात्, अर्थात् यदा पूर्वपरयोः इति ग्रहणं न भवेत् तदा एकस्यैव स्थाने स्यात्। कथं? नोभे सप्तमी पंचम युगत प्रकल्पिके भवतः। तात्पर्यं किमस्ति? आद्गणः इति सूत्रे इकोणित् सूत्रस्य सूत्रात् अच् इति अनुवर्तते। आत् इति पंचमी निर्देशः, अच् इति सप्तमी निर्देशः। उभय निर्देशे पंचमी निर्देशो बलीयान् इति कश्चन नियमः वर्तते। अयमपि नियमः वर्तते, उभय निर्देशे क्वचित् सप्तमी निर्देशोपि बलीयान् भवति,
यथा तत्र दीर्घात् इति सूत्रे पदान्तात् वा इति सूत्रे च दीर्घात् इति सूत्रे छे च इति सूत्रेण छे इत्यस्य तुक् इत्यस्य च अनुवृत्तिर्भवति। तेन दीर्घात् परस्य छस्य तुगागमः इति अर्थः न भवति। यतोहि तुक् इति यः आगमः सः कित् वर्तते, कित्वात् सः स्वकीयस्य उद्देश्यस्य अन्त्यावयवः कित् भवति इति कृत्वा अत्र यः छे इति सप्तमी निर्देशः तस्य प्राधान्यत्वात् अत्र पंचम्याः अत्र षष्ठी प्रकल्पकत्वं भवति। तेन छकाराभ्यो हि पूर्वत्व विशिष्टस्य दीर्घस्य अत्र तुगागमः भवति। तेन चेच्छिद्यते इत्यादि प्रयोगाः तत्र साधिताः वर्तन्ते। एवमेव अत्रापि युगपत् पंचमी सप्तमी पंचम्योः निर्देशः वर्तते, किन्तु सामान्य रूपेण एककालावच्छेदेन तत्र षष्ठी प्रकल्पकत्वं कस्य उभयोः न भवितुमर्हति इति कृत्वा अत्र कस्यापि षष्ठी निर्दिष्टेत्वं न स्यात्। षष्ठी निर्देशः कश्चन न वर्तते सूत्रे, यतोहि अचि इति सप्तम्यन्तं पदम् आत् इति तावत् पंचम्यन्तं पदम्। अतएव अत्र कथयति काशिकाकारः नोभे सप्तमी पंचम युगपत् प्रकल्पिके भवतः इति। फलतः अत्र किं स्यात्, अत्र पूर्वपरयोः स्थाने एव एकादेशः भवति। अपि च अत्र प्रश्नः भवति एकग्रहणं किमर्थम् अत्र वर्तते। एकः पूर्वपरयोः सूत्रं केवलं पूर्वपरयोः इत्येव स्यात्। पूर्वपरयोः आदेशः भवति। कः आदेशः, यत्र गुणः आदेशः, वृद्धिः आदेशः, दीर्घादेशः, ते आदेशाः यथा संप्राप्ताः भविष्यन्ति। एकग्रहणस्य का आवश्यकता इति प्रश्नः। तदा उच्यते एकग्रहणं पृथक् आदेश निवृत्त्यर्थम्। पृथक् प्रत्येकम् अत्र स्थानिनः अत्र आदेशः न भवति। अन्यथा किं स्यात्, पूर्वस्यापि स्यात् परस्यापि स्यात्, पृथक् आदेशः स्यात्। तस्य निवृत्त्यर्थम् अत्र एकग्रहणं क्रियते, यत् उभयोः स्थाने एकः एव आदेशः भवति, पृथक् पृथक् आदेशः न भवति। अन्यथा किं स्यात्, स्थानिभेदात् भिन्नादिषु न द्वौ आदेशौ स्यात्। यथा भिन्न इत्यत्र भवति, भिद धातोः ता प्रत्ययः भिदता इति भवति। रदाभ्यां निष्ठात्मनः पूर्वस्य च तः इति सूत्रेण अत्र तकारात् परस्य अत्र निष्ठा तकारस्य नकारः भवति, प्रकृति घटक दकारस्यापि नकारः भवति कालावच्छेदेनैव। तथैव अत्र भिन्नादिषु न त्ववत् द्वौ आदेशौ अत्र स्याताम् स्थानिभेदात्। अर्थात् गुणः इत्यत्र गुणद्वयं स्यात्। एवं रीत्या अत्र यथा अत्र भिन्नादिषु भिन्नः छिन्नः इत्यत्र नकारद्वयं भवति, तकारस्य स्थानेपि दकारस्य स्थानेपि भवति। एवं रूपेण अत्र तादृशः दोषः प्रसज्येत, तद्दोषनिवारणाय अत्र एकग्रहणं क्रियते इत्येवं रूपेण काशिका ग्रन्थे एतस्य सूत्रस्य व्याख्यानं संजायते। वयं तावत् भाष्यग्रन्थं पश्यामः। भाष्यकारः एतद्विषये किं विचारयति। भाष्यकारः अपि पूर्वम् एकग्रहणविषये एव चिन्तयति। कथयति एकवचनं किमर्थम्। विचारयामस्तावत् एकग्रहणविषये एव कथं प्रश्नः उत्थापितः भगवता भाष्यकारेण। तद्विषये कैयटः अत्र चिन्तयति। सः कथयति स्थानिभेदात् आदेशद्वय प्राप्तेः तन्निवृत्त्यर्थम् एकग्रहणम् इति वक्तुं शक्यते। तस्य उत्तरम् एकग्रहणं किमर्थम् इति। किन्तु किमस्ति, अत्र आद्गुणः इत्यादौ
आदेशः एकः एव वर्तते, गुणरूपः एकः आदेशः। आद्गुणः इत्यादौ यदा एकः एव आदेशः, तो एकस्यैव आदेशस्य सूत्रे ग्रहणात् संख्यायाश्च विवक्षितत्वात्, अतः शब्दोपात्त या संख्या तस्याः त्यागे न किमपि कारणं वर्तते। फलतः शब्दोपात्त संख्यातः कारणाभावात् गुणभेदे प्रधानस्य अभेदात्, गुणभेदेपि प्रधानस्य अभेदः भवति, अतः स्थानिभेदेपि एकस्यैव आदेशस्य प्रसक्तिः अत्र स्यात्। जय श्री राम। अतः यदा एकस्यैव आदेशस्य अद्गुणः इत्यनेन प्रसक्तिः स्यात् स्थानभेदेपि, यतो हि गुणरूपः एकः आदेशः एक एव कथितः वर्तते, तर्हि एकग्रहणं विनापि यदा एकादेशः भवति तर्हि एकग्रहणं किमर्थम् इति प्रश्नः। इति कैयटः भाष्यग्रन्थस्य विचारं कृतवान्। तत्र भाष्यकारः वदति, वार्तिककारश्च, एकवचनं पृथक् आदेशप्रतिषेधार्थम्, अर्थात् एकः पूर्वपरयोः इति सूत्रे यत् एकग्रहणं कृतं वर्तते तत् एकः आदेशः यथा स्यात्, एकवचनं न अर्थात् एक इति वचनकथनम्, एकः आदेशो यथा स्यात्, एकः एव उभयोः स्थाने भवेत्, पृथक् पृथक् आदेशः मा भूत् इति। अर्थात् आदेशस्य विधेयत्वात् तस्य प्राधान्यं भवति। प्रधान विषये तत्र तावत् संख्या अविवक्षिता भवति, यथा गृहं सम्मार्ष्टि। गृहं सम्मार्ष्टि इत्यत्र गृहम् इत्यत्र या एकत्व संख्या सा अविवक्षिता भवति। गृहं सम्मार्ष्टि इत्यादौ संख्यायाः अविवक्षितत्वात् स्थानिभेदात् द्वौ अपि आदेशौ स्याताम्, यतो हि स्थानिभेदः, यौ यौ स्थानिनौ निर्दिष्टौ तत्र तयोः स्थाने तत्र पृथक् पृथक् एव आदेशोऽपि स्यात्। यथा अत्र माला इन्द्रः इति वर्तते, अत्र आकार घटकस्य स्थाने आकारः स्यात्, अत्र इ इत्यस्थाने एकारः स्यात्। अत्र एवं रूपेण पृथक् पृथक् गुणः रूपः एकादेशः स्यात्। एवमेव उपेन्द्रः इत्यत्र उपघटकस्य अकारस्थाने अकारः गुणः स्यात्, इन्द्रः इति इकारस्य स्थाने ए गुणः स्यात्। एवं स्थिति भवितुमर्हेत् चेत् एक ग्रहणं न क्रियते, तदा अतएव अत्र उच्यते द्वौ अपि आदेशौ सत्याम्, अतएव अत्र एक ग्रहणं कृतं वर्तते। अत्र कैयट कथन विषये नागेशः किञ्चित् विचारयति। कैयटः यत् कथितवान् यत् गृहं सम्मार्ष्टि इत्यादौ संख्यायाः अविवक्षा वर्तते, अत्र विधेयं वर्तते सम्मार्ष्टि इति, गृहम् इति वर्तते उद्देश्यम् इति, आदेशस्य प्राधान्यं भवति, उद्देश्यस्य अप्राधान्यं भवति। तो गृह इति अनुवाद्यं वर्तते, तो गृहस्य अनुवाद्यत्वेन तत्र संख्या अविवक्षिता वर्तते। अत्र तु विधेयगतत्वात् तद्विवक्षैव, अर्थात् विधेयगतस्य संख्या विधेयगतायाः संख्यायाः तत्र विवक्षा भवति, उद्देश्य घटकस्य तत्र संख्यायाः अविवक्षा न भवति इति तात्पर्यं वर्तते। तस्मात् अनन्ताच् परावर्णानाम् अत्रोद्देश्यतया प्रत्येकं तेषु एकैक गुणवत्, अतः अनन्ताच् परावर्णानाम् अत्रोद्देश्यतया प्रत्येकं तेषु एक गुणवत् शब्दोपात्त पूर्व पर रूपानुवाद्य भेदेनापि
आदेश भेदः भवितुमर्हेत् यदा एक ग्रहण न क्रियते इति नागेशः अत्र प्रतिपादयति। अग्रे तावत् वार्तिककारः कथयति कात्यायनः न वा द्रव्यवत् कर्मचोदनायां द्वयोरेकस्याभिनिर्वृत्तेः उच्यते एतद् भवतः कथनं नोचितम्। अर्थात एक पदानुप्रयोगम प्रयोग प्रकथन करणीयम्। अर्थात एतत् प्रयोजनं यद् दत्तं वर्तते भवता एक ग्रहणस्य तत् उचितं नास्ति। कथमिति यतो हि शास्त्रे यादृशः विचारः भवति तत्र लोक व्यवहारं दृष्ट्वापि कार्यं क्रियते। लोक व्यवहारे किं भवति अत्र तं लोक व्यवहारमेव स्मारयति भाष्यकारः। द्रव्यवत् कर्मचोदनायां द्वयोः एकस्य अभिनिवृत्तेः एकः आदेशः भविष्यति। द्रव्यवत् कर्मचोदनायाम् अर्थात अत्र द्रव्य संबंधी यत् कार्यं वर्तते तत्र कार्य प्रतिपादनायां द्वयोः द्रव्योः स्थाने एकस्य अभिनिवृत्तिः दृश्यते। तद्रूपः अत्रापि एकादेशः भवति। द्रव्येषु कर्मचोदनायां द्वयोः एकस्य अभिनिवृत्तिर्भवति। कथं यदा कश्चन उच्यते अनयोः पूलयोः कटं कुरु। अत्र लोकभाषायाम् अत्र कट निर्माण तृण विशेषस्य यः समुदायः बद्धः समुदायः तस्य पूला इति संज्ञा भवति। लोके पूरा इति आधुनिक समये कथ्यते। यथा धान्यस्य तत्र यः समूहः भवति एवं अन्यस्य तत्र तस्य विषये पूला इति संस्कृत भाषा शब्दे हिंदी भाषायां पूरा इति उच्यते। अधुनापि लोके एतादृशः व्यवहारः दृश्यते। तो अनयोः पूलयोः कटं कुरु। अत्र कट निर्माणोपयोगी यत् तृणं तस्य यः समुदायः पुञ्जः पूला इति शब्देन तादृशः बद्धः वर्तते तत्र उभयोः पूलयोः कटं कुरु अत्र उच्यते। तो उभयोः पूलयोः एकस्यैव कटस्य निर्माणं भवति। यतो हि कटस्य यदा तत्र तस्य स्वरूपं बृहद् वर्तते तर्हि अधिकस्य तृणस्य आवश्यकता भवति। तो अनयोः एवं रूपेण अनयोः पूलयोः कटं कुरु इति एकस्य कटस्य करणस्य आवश्यकता भवति। उभयोः स्थाने उभयोः पूलयोः विषये एकस्य कटस्य निर्माणम् अत्र क्रियते। एवं रूपेण अत्र द्वयोः एकस्य अभिनिवृत्तिः अत्र दृष्टा। एवमेव तत्र यथा घटस्य निर्माणं भवति कपालद्वय संयोग सति घटः निर्मितः भवति। तदा उच्यते अनयोः मृतपिण्डयोः कपालयोः घटं कुरु एवं उच्यते। अत्रापि पिण्डद्वयेन घटस्य निर्माणं क्रियते। घटः एकः पिण्डद्वयम्। एवमेव अत्रापि स्थानिनोः स्थाने एकः आदेशः भविष्यति स्वयमेव। अत्र नावश्यकता वर्तते एक ग्रहणस्य। न चोच्यते एकमिति एकं चासु करोति। किं पुनः कारणं द्रव्येषु कर्मचोदनायां द्वयोः एकस्य अभिनिवृत्तिर्भवति इति पुनः प्रश्नः जायते। अत्र किं कारणं कश्चैवं भूतः हेतुः यद् द्रव्येषु कर्मचोदनायां द्वयोः द्रव्योः स्थाने एकस्य अभिनिवृत्तिः अर्थात् उत्पत्तिर्भवति। किमत्र प्रयोजनं वर्तते तदा उच्यते तच्चैकवाक्यभावात् इति वार्तिकग्रन्थः। एकवाक्यभावात् द्रव्येषु कर्मचोदनायां द्वयोः एकस्य अभिनिवृत्तिर्भवति। एकवाक्यभावात् एकवाक्यभावात् इत्यस्य किं तात्पर्यं वर्तते? तस्य तात्पर्यं कैयटः कथयति एकभावादिति इति प्रतीकमादाय यथोपात विशिष्ट कारकान्विता क्रियैव साध्यमाना वाक्यार्थः। अतएव वाक्यपदीकारः क्रियावाक्यार्थः
इत्यपि वाक्यार्थ विवेचनायां कथितवान्। कीदृशी क्रिया वाक्यार्थः भवति? यथोपात्त विशिष्ट कारकान्विता क्रिया, यथोपात्त विशिष्ट कारकान्विता क्रिया एव साध्यमाना वाक्यार्थः भवति इति तात्पर्यम् अत्र ब्रूते प्रदीपकारः। एतस्य विषये नागेशः कथयति, यत्संख्याकं यद्रूपं कारकम् उपात्तं तत्संख्याकेन तद्रूपोपात्तेन अन्विता क्रिया एव वाक्यार्थः भवति। अत्र साध्यमाना वाक्यार्थः, अत्र साध्यमाना इत्यस्य किं तात्पर्यम्? एवं च भूत भव्य न्यायेन यद्रूपेण क्रिया विशिष्टस्य साध्यत्वं बुद्धं तत्रैव संबंधिनः सिद्धस्य साधनत्वकल्पनात् एकत्वं कटस्य उपात्त संख्यायाः अविवक्षायां मानाभावात् इति भावः। एवं व्याख्याने ऐक्य भावात् इति भाष्य सामंजस्यं कथं तद्विषये अत्र इति चिन्त्यं वर्तते। तस्मात् अत्र एकवाक्याभावात् इति वाक्यस्य अर्थः कैयटः स्वरीत्या विदधाति। एकवाक्ये अनेक साधनैक विधेये एकस्य विधेयत्व प्रतीतिः इति एकवाक्य भावात् इत्यस्य तात्पर्यं वर्तते। यथा प्रकृते वाक्ये अतएव अस्य पूलस्य कटं कुरु, अस्य च पूलस्य कटं कुरुविति इति वाक्यभेदेन अनेक कटस्य निषेधत्व प्रतीति भवति, अर्थात् एकस्य कटस्य प्रतीति अत्र जायते। अत्र तावत् अग्रे भाष्यकारः कथयति, यत् तावत् उच्यते एक वाक्य भावान् इति तन्नः, अर्थात् एक वाक्य भावात् द्रव्येषु कर्मचोदनायां द्वयोरेकस्य अभिनिर्वृत्तिर्भवति यद् भवतः कथनं वर्तते तन्न समीचीनम्। कथम्? अर्थात् प्रकरणाद् वा लोके द्वयोः एकस्य अभिनिवृत्तिर्भवति। प्रकरणम् अर्थः तादृशः भवति येन तथा करणीयं स्यात्, अथवा तादृशं प्रकरणं भवति तेनापि तथा कार्यं कर्तुं शक्यते। तो अर्थात् प्रकरणाद् वा लोके द्वयोः एकस्य अभिनिवृत्तिर्भवति, अर्थो वा अस्य एकेन भवति अथवा अर्थो वा अस्य एकेन भवति, प्रकृतं वा तत्र भवति, अर्थात् प्रकृतमपि तादृशं स्वरूपं जायते। प्रकृतं नाम प्रकरणं, प्रकृतं वा तत्र तादृशं भवति। इदम् एकमेव कर्तव्यम्। एवं भूतः तत्र प्रकरणः, एवं भूतं तत्र प्रकरणं भवति। आतश्च अर्थाद् वा प्रकरणाद् वा व्याकरणेऽपि अन्यत्र द्वयोः स्थानिनो द्वौ आदेशौ भवतः। एवं लोके एव न भवति, व्याकरणेऽपि तथा दृश्यते। यत् अर्थदृष्ट्या अर्थाद् वा प्रकरणाद् वा अथवा तादृशं प्रकरणं भवति, तेन व्याकरणेऽपि द्वयोः स्थानिनोः द्वौ आदेशौ भवतः। कथं? यथा रदाभ्यां निष्ठातो नः पूर्वस्य चदः, तो रदाभ्यां निष्ठातो नः पूर्वस्य चदः भिन्नः इत्यत्र अत्र रेफात् दकारात् परस्य निष्ठा तकारस्य नकारः भवति। अत्र भिद् इति तत्र दकारः वर्तते, तस्मात् परः अत्र तकारः वर्तते। तो तकारस्थाने नकारः भवति रदाभ्यां निष्ठातो नः पूर्वस्य चदः इति सूत्रेण। अथ च भिद् घटकस्य दकारस्यापि नकारः भवति। तो उभयोः भिन्नयोः स्थानिनोः स्थाने अत्र नकारादेशः भवति। अत्र एकः स्थानी भवति तकारः, एकः भवति दकारः। उभयोः स्थाने अत्र नकारः जायते, तेन भिन्नः छिन्नः एवं रूपेण प्रयोगः दृश्यते। एवमेव अपरं सूत्रं वर्तते उभौ साभ्यासस्य। उभौ साभ्यासस्य इति यत् सूत्रं वर्तते
एतत् सूत्रं तत्र कथयति यत् यत् उभौ साभ्यासस्य इति सूत्रमत्र वदति। कथयामि तावत् यत् साभ्यासस्यानितेः उभौ नकारौणत्वं प्राप्नुतः निमित्ते सति। उभौ नकारो नाम तत्र धातु घटकः नकारः, उपसर्ग घटकः नकारः। तत्र यथा अत्र प्राणिणत्, तो प्राणिणत् इत्यत्र अत्र प्राणिणत् इत्यत्र उभौ अभ्यासस्यापि क्षमताम् अभ्यास घटकस्य अनभ्यास घटकस्य उभयस्य नकारस्य स्थाने अत्र भवति तत्र णकारः प्राणिणत् इत्यत्र। अत्र अभ्यासः नि इति न इति अनभ्यासः उभयोः स्थाने अत्र णकारः भवति उभौ साभ्यासस्य इति सूत्रेण। तो अत्र द्वयोः स्थानिनोः द्वौ आदेशौ भवतः द्वयोः स्थानिनोः एकादेशः न भवति, द्वयोः स्थानिनोः तत्र भिन्नः भिन्नः आदेशः भवति। तदाभ्यां निष्ठातुनः पूर्वसिद्ध इति सूत्रेण उभौ साभ्यासस्य इति सूत्रेण। परन्तु भाष्यकारः अग्रे कथयति एवमेव एतादृशः प्रयोगः अत्र नास्ति, अपि तु भिन्नः अपि स्वरूप विशेषः अत्र प्राप्यते। कथं यदुक्तं व्याकरणेऽपि अन्यत्र द्वयोः स्थानिनोः एकादेशः भवति, एवमपि अस्ति व्याकरणे यद्द्वयोः स्थानिनोः एकः आदेशः भवति। कथं यथा ज्वर त्वर सृक् व्यवि मवामुपधायाश्च। एतत् सूत्रम् अत्र किं करोति यत् उभयोः स्थाने अत्र कार्यं करोति। अर्थात् अत्र एतत् सूत्रम् अत्र ज्वरत्वर इति यत् सूत्रं वर्तते एतत् सूत्रम् अत्र उपधा वकारयोः ऊठ् इति संप्रसारणं विदधाति। ज्वर इत्यत्र वकारः अकारश्च वघटकः अकारः वकारः उभयोः स्थाने ऊठ् इति संप्रसारणं करोति। ज्वरादीनाम् उपधा वकारयोः ऊठ् स्यात् क्वौ हलादौ अन्नासिकादौ च प्रत्यये इति सूत्रार्थः वर्तते। एवमेव अपरं सूत्रं वर्तते भ्रश्यो रोपधयोरमन्यतरस्याम् इति सूत्रं वर्तते। अत्र रेफस्य उपधायाः स्थाने भ्रश् इति धातु, तत् भ्रश् इत्यत्र रेफस्य स्थाने उपधायाश्च स्थाने अत्र रम इति आगमं विदधाति। ते एवमपि व्याकरणे अस्ति यत्र उभयोः स्थाने एकः आदेशः भवति। तर्हि कथं भवान् कथयति यत् एकस्य स्थाने एकः आदेशः भवति, द्वयोः स्थानिनोः स्थाने भिन्नौ भिन्नौ आदेशौ भवतः व्याकरणे। किन्तु व्याकरणे एवमपि उदाहरणं वर्तते यत् द्वयोः स्थानिनोः एकः आदेशः भवति। यथा अत्र ज्वरत्वर स्रव्यवि मावामुपधायाश्च अत्र उभयोः स्थाने ज्वर इत्यत्र वकारस्थाने रेफ तत्र उपधाभूतस्य अकारस्य स्थाने च अत्र ऊठ् इति आगमः ऊठ् इति आदेशः भवति। भ्रश्योरोपधयोरमन्यतरस्याम् इत्यत्र रेफस्य उपधायाश्च स्थाने अत्र रम इति
क्षमताम् अम इति भवति एवं रूपेण अत्र भाष्यकारः अत्र विचारयति किमत्र करणीयं। तदा सः कथयति इह तावत् ज्वर त्वर श्रीव्यवि मावामुपधायाश्च इति यत् सूत्रं वर्तते आस्तां द्वौ ऊठौ नास्ति दोषः। अत्र कथम एकः एव ऊठ भवान् क्रियते भवता क्रियते द्वौ ऊठौ स्यातां न कश्चन दोषः। सवर्णदीर्घत्वेन तत्र सिद्धं भविष्यति तर्हि अत्र कश्चन दोषः। अत्र भ्रजोरोपधयोरमन्यतरसाम् इति यत् उच्यते तदा तत्र उच्यते भ्रजोरोपधयोः लोपः आगमः रम विधीयते। भ्रजोरोपधयोरमन्यतरस्याम् इति सूत्रेण भ्रजारोपधयोः लोपः भवति रम इति आगमस्य तत्र विधीयते। एवं नास्ति यत् रोपधयोः अत्र रम इति आगमः भवति अपितु रोपधयोर्लोपः भवति रम इति आगमः विधीयते। अतः तत्रापि न दोषः। तेनैव तत्र तयैव रीत्या तत्र समाधानं भविष्यति। अतः पृथक् पृथक् स्थाने पृथक् पृथक् एव आदेशः होति। अयमेव विचारः तत्र सर्वसम्मतः दृश्यते। यदुच्यते अर्थात् प्रकरण अथवा तादृशं तत्र विधानं भवति तदपि न शोभनम्। यदुच्यते अर्थात् प्रकरणाद्वेति तन्न किं कारणम् एकवाक्यभावादेव लोके द्वयोः एकस्याभि अनिवृत्तिर्भवति। एकवाक्यभावादेव एकवाक्यभावस्य सत्त्वादेव लोके द्वयोः स्थाने एकस्य अभिनिवृत्तिर्दृश्यते अर्थात् विधानं दृश्यते। आतश्च एकवाक्यभावात् अत्र भवान् कथयति एकवाक्यभावात् लोके द्वयोः एकस्य अभिनिवृत्तिर्भवति। किन्तु अंगहि भवान् ग्राम्यं पांशुरपादमप्रकरणज्ञमागतं ब्रवीतु अनयोः पूलयोः कटं कुरु। तत्र भवान् ग्राम्यं पांशुरपादम् अप्रकरणज्ञं तत्र एवं भूतः कश्चन जनः यः ग्राम्यः वर्तते तत्र पांशुरपादं तस्य पादयोः पादौ तत्र धूलधूसिरौ वर्तेते अप्रकरणज्ञं। किं प्रकरणम् अत्र चलति तस्य विषये तस्य ज्ञानं नास्ति। एवं भूतम् अप्रकरणज्ञम् आगतं भवान् कथयतु अनयोः पूलयोः कटं कुरु अनयोः मृतपिण्डयोः घटं कुरु। तेन किं करिष्यति सः एकम एव असौ करिष्यति अर्थात् एकं कटं करिष्यति एकं घटं करिष्यति। तदा प्रश्नः भवति कथं भगवान् तर्हि कथितवान् यद् व्याकरणेऽपि अन्यत्र द्वयोः स्थानिनोः द्वौ आदेशौ भवतः रदाभ्यां निष्ठातो न पूर्वस्य च दः उभौ साभ्यासस्य इति भवान् कथं कथितवान्। यदा अपकरणज्ञः अपि जनः तत्र तादृशवाक्ये कथिते सति उभयोः तत्र एकस्यैव कटादेः तत्र अभिनिर्वृत्तिं करोति तर्हि अत्र रदाभ्यां निष्ठातो न पूर्वस्य च दः तेषाम् उदाहरणानां का गतिः भविष्यति इति प्रश्नः जातः। तदा उच्यते अत्रापि न दोषः। अत्र वाक्यद्वयम् एकं वाक्यं नास्ति तत्र विधायकं वाक्यं द्वयम्। प्रथमं वाक्यं वर्तते रदाभ्यां निष्ठातो न रेफात् दकारात् परस्य निष्ठात् तकारस्य नकारः भवति इति एकं वाक्यम्। अपरं वाक्यं वर्तते पूर्वस्य च दः निष्ठापूर्वस्य दकारस्य स्थानेपि दकारः भवति नकारः भवति। पूर्वस्य अर्थात् रदाभ्यां तत्र निष्ठातः पूर्वस्य दकारस्य स्थानेपि तत्र नकारः भवति इति द्वितीयं वाक्यं वर्तते। एवं रीत्या अत्र वाक्यद्वयम् अत्र वर्तते।
तत्र प्रश्नः भवति, सूत्रं तु एकमेव पठितं वर्तते, तर्हि वाक्यद्वयस्य परिकल्पना तु भवतः वर्तते, न तु सूत्रकारस्य इयं कल्पना। तर्हि कथम् अत्र वाक्यद्वयस्य स्वरूपम् अत्र तिष्ठेत् इति प्रश्नः जायते। तत्र भाष्यकारः कथयति कथं योगविभागः करिष्यते। अत्र योगविभागः अस्माभिः करिष्यते। रदाभ्यां निष्ठातो न इति प्रथमः योगः, पूर्वस्य च दः इति द्वितीयः योगः। अनया रीत्या तत्र प्रत्येकं वाक्येन प्रत्येकम् आदेशस्य विधानं, निष्ठा तकारस्य स्थाने रदाभ्यां निष्ठातो न इति वाक्येन विधानम्, एवं निष्ठातः पूर्वघटकस्य दकारस्य स्थाने पूर्वस्य च दः इति वाक्येन विधानम्। अतः भिन्नं विधायकं वाक्यम्, एवं स्थानिनोः अपि भिन्नता वर्तते, अतः न कश्चन दोषः। तर्हि उभौ साभ्यासस्य इति का गतिः स्यात्? तदा उच्यते तत्र न कश्चन दोषः। कथमिति? उभौ ग्रहण सामर्थ्यात्। तत्र उभौ इति कथितौ वर्तेते, उभौ इति ग्रहणं वर्तते, तेन उभयोः स्थाने तत्र आदेशो भवतः। अत्र उभौ ग्रहण सामर्थ्यात् द्वौ आदेशौ अत्र भविष्यतः। एवं अत्र भाष्यकारः अत्र समाददाति। अत्र कैयटः कथयति प्राणिणीषति इत्यादौ अनितेः इत्यनेन उपसर्गादन्यतरस्य इति नकारसरणत्वे सिद्धे साभ्यासस्य इत्येतावतैव, अर्थात् उभौ साभ्यसित सूत्रेणैव द्वयोः नकारयोः णत्वं सिद्धम्, उभौ ग्रहणम् आदेश निर्देशार्थं विज्ञायते। यत् साभ्यास्य स अनितेः उभौ नकारो भवतः इति निर्देशात् उभौ इति ग्रहणं वर्तते। तदेवम् एक ग्रहणं प्रत्याख्यातम्, अतः एक ग्रहणे तत्र आवश्यकता न वर्तते। आद्गुणः इत्यादौ संख्यायाः शब्दोपात्तायाः विवक्षणात् यत्र तु संख्या न विवक्षते तत्र लक्ष्य सिद्धेः अविवक्षितत्वे हेतुः एवं रूपेण अत्र समाहत। अत्र भाष्यकारः कात्यायनश्च कथयतः तत्रावयवे शास्त्रार्थ संप्रत्ययो यथालोके। तत्रावयवे शास्त्रार्थ संप्रत्ययः प्राप्नोति। तत्र अवयवे शास्त्रार्थ संप्रत्ययः। शास्त्र अवयवे नाम तत्र अवयव नाम व्यक्ति समुदायापेक्षः एकः व्यक्तिः अवयवः। व्यक्ति समुदायापेक्षा एकः व्यक्तिः अवयवः भवति, तत्रैव शास्त्रीयं कार्यं प्राप्नोति इति तत्रावयवे शास्त्रार्थ संप्रत्यय इत्यस्य तात्पर्यम्। तावतैव शास्त्रार्थस्य अनुष्ठानं न तु सर्वासु व्यक्तिषु अनुष्ठानं भवति शास्त्रार्थस्य इति तात्पर्यं कैयटः अत्र उद्घाटितवान्। तो तत्रावयवे शास्त्र संप्रत्ययः प्राप्नु यथा लोके तद् यथा वसन्ते ब्राह्मणोऽग्नेन आदधीत इति अत्र वाक्यं वर्तते। ब्राह्मणः वसन्तकाले गार्हपत्यादीनाम् अग्नीनाम् आधानं कुर्यात् इति सकृत आधाय कृतः शास्त्रार्थः इति कृत्वा पुनः प्रवृत्तिर्न भवति। यतो सकृत आधाय कृतः शास्त्रार्थः अत्र संजातः यत् एकवारमेव तथा कुर्यात्, न पुनः प्रवृत्तिर् इति कृत्वा पुनः प्रवृत्तिर्न भवति। एवं विधानेन पुनः प्रवृत्तिर्न भवति। एवं यथा गर्भाष्टमे ब्राह्मण उपनेयः, गर्भात् अष्टमे वर्षे अत्र ब्राह्मण भटोः उपनयन संस्कारः करणीयः इति नियमः वर्तते। इति सकृत उपनीय कृतः, तो एकवारं तत्र तादृशम् उपनयनादि संस्कारं कृतवान् इति शास्त्रार्थः इति कृत्वा एवं शास्त्रस्य अर्थानां विचारः इति कृत्वा तस्य तत्र विधानं कृत्वा पुनः प्रवृत्तिर्न भवति, पुनः तत्र उपनयन संस्कारः पुनः न भवति इत्यर्थः। तथा त्रिहृदयङ्गमाभिरद्भिरशब्दाभिरूपस्पृशेत्, तो त्रिः हृदयङ्गम
हृदयंगम आभि अदभि अशब्दाभि उपस्पृशे। तो त्रिहि हृदयंगम आभि अदभि अशब्दाभि त्रिहि उपस्पृशेत् इति अत्र वाक्यं वर्तते। अत्र सकृत उपस्पृश्य कृतः शास्त्रार्थः इति कृत्वा पुनः प्रवृत्तिर्न भवति इत्यर्थः। एवं विहापि आद्गुणः इति सूत्रे इत्यर्थः। खट्वेन्द्रः अत्र खट्वादन इन्द्रः इत्यत्र खट्वेन्द्रे कृतः शास्त्रार्थः इति कृत्वा मालेन्द्रादिषु पुनः तत्र तादृशशास्त्रस्य प्रवृत्तिर्न भवति, अर्थात् तत्र कार्यं विचारं विनैव तद्रीत्यैव प्रवर्तते इत्यर्थः। एवम् अत्र विचारं कृतवान् अत्र कैयटः भाष्यकारः तत्र भाष्यकारः वार्तिककारश्च कृतवन्तौ। कैयटः अत्र कथयति व्यक्तिसमुदायापेक्षया एका व्यक्तिः अवयवा। यत्र व्यक्तिसमुदायः वर्तते तदपेक्षया एका व्यक्तिः तत्र अवयवः भवति, तत्रैव शास्त्रीयं कार्यं प्राप्नोति। तावतैव शास्त्रस्य अनुष्ठानात् न तु सर्वासु व्यक्तिषु अत्र अनुष्ठानं भवति। एकस्यां व्यक्तौ शास्त्रस्य अनुष्ठानात् तत्रैव प्रवृत्तिर्जायते, न तु सम्पूर्णशास्त्रविषये तादृशी प्रवृत्तिर्भवति। अग्रे तावत् वार्तिकं वर्तते यत् सिद्धं तु धर्मोपदेशने नवयववि ज्ञानात् यथा लौकिक वैदिकेषु। धर्मोपदेशने अनवयवि ज्ञानात् सिद्धम् एतत् सिद्धम्। कथं सिद्धम्? धर्मोपदेशनम् इदं शास्त्रम्, इदं व्याकरणशास्त्रं धर्मोपदेशनं वर्तते। अतः धर्मोपदेशने च अस्मिन् शास्त्रे अनवयवेन शास्त्रार्थः सम्प्रतीयते। अवयवैर्शास्त्रार्थः न सम्प्रतीयते, अपि तु अनवयवेन शास्त्रार्थः सम्प्रतीयते। यथा लौकिक वैदिकेषु कृतान्तेषु, कृतान्तेषु नाम सिद्धान्तेषु, यथा लौकिक सिद्धान्ते वैदिक सिद्धान्ते च तत्र तावत् लोके कीदृशः सिद्धान्तः वर्तते। लोके सिद्धान्तः वर्तते तत्र शास्त्रं कथयति ब्राह्मणो न हन्तव्यः सुरा न पेया इति वाक्यद्वयम् अत्र कथितं वर्तते। अत्र किं भवति? ब्राह्मणमात्रं न हन्यते सुरामात्रं न पीयते इति तात्पर्यं तस्य। अत्र ब्राह्मणो न हन्तव्यः ब्राह्मण इति शब्दे एकवचनं वर्तते, सुरा न पेया इत्यत्रापि एकवचनं वर्तते। तर्हि एकं ब्राह्मणम् आहत्वा अन्ये ब्राह्मणाः हन्तव्याः, एकां सुराम् अपीत्वा अन्याः सुराः पेयाः इति तत्र विवेचनं भवितुमर्हेत्। अतः किम् एतद् भवितुमर्हति वा? उच्यते यदि च अवयवेन शास्त्रार्थ संप्रत्ययः एकं च ब्राह्मणं महत्वा एकां च सुराम् अपीत्वा अन्यत्र कामचारः स्यात्। यदा अत्र व्यक्तिपक्षः तत्र आश्रियते ब्राह्मणो न हन्तव्यः सुरा न पेया, तर्हि किं स्यात्? अवयवेन शास्त्रार्थ संप्रत्ययः स्यात्। केवलम् अवयवेनैव शास्त्रार्थस्य तत्र विधानं भवितुमर्हेत्। एकं ब्राह्मणं महत्वा एकां च सुराम् अपीत्वा अन्यत्र, अर्थात् अन्यत्र ब्राह्मण हनने सुरापानापाने तत्र कामचारः स्यात्। कामचारः नाम स्वेच्छा स्यात्। तथा पूर्वया ब्राह्मणः प्रत्युत्थेयः, पूर्वया ब्राह्मणः उत्युत्थेयः अत्र कथितं वर्तते। किं दातुर्यं वर्तते? विद्वांसः क्षम्यताम्, अत्र तत्र कश्चन प्रसारणे दोषः समागतः। अस्तु तावत् अत्र यदा पूर्वया ब्राह्मणः प्रत्युत्थेया इति कथनं वर्तते
तत्र पूर्ववयो मात्रं प्रति उत्थीयते एवं नास्ति एकं प्रति उत्थीयते अन्यान् प्रति नोत्थीयते। यदि च अवयवेन शास्त्रात् सम्प्रत्ययः स्यात् तर्हि एकं पूर्ववयसं प्रति उत्थाय अन्यत्र कामचारः स्यात्, अन्यस्य विषये तत्र कामचारः स्यात्। तथा वेदे अयं तत्र उदाहरण विशेषः वर्तते लोकविषये, वेदे भी तथा वर्तते। यथा वेदे वर्तते, वेदे खलु अपि वसन्ते ब्राह्मणः अग्निष्टोमादिभिः क्रतुभिः यजेत्। वसन्तकाले यः ब्राह्मणः सः अग्निष्टोमादिभिः यागैः तत्र यजेत् इति आगतमत्र। तो अग्न्याधान निमित्तं वसन्ते वसन्ते इज्जते। यतो हि अग्न्याधानं वसन्ते ब्राह्मणाः कुर्वन्ति इति कृत्वा अग्न्याधान निमित्तं वसन्ते वसन्ते इज्जते, अर्थात् यागः क्रियते इत्यर्थः। यदि च अवयवेन शास्त्रार्थ सम्प्रत्ययः स्यात् तर्हि सकृदृष्ट्वा पुनः इज्जायां न प्रवर्तते। अर्थात् एकस्मिन् वसन्तकाले तत्र अग्न्याधानं विधाय तत्र अग्निष्टोमस्य यजनं भवेन्नाम पुनः यह वसन्तकालः गच्छति तस्मिन् समये अग्न्याधानादिकं कार्यम् इत्यादिकार्यं च न प्रवर्तेत। एवं रीत्या तत्र किं भवति यत् प्रतिवसन्तं कार्यं क्रियते, अग्न्याधानादिकं यागादिकं कर्म क्रियते, अनेन सिद्ध्यते। एवं उभयथा हि लोके दृश्यते अवयवेनापि शास्त्रार्थ सम्प्रत्ययः अनवयवेनापि। उभय स्थिति अत्र लोके दृश्यते। अवयवेनापि शास्त्र सम्प्रत्ययः जायते, अनवयवेनापि भवति। प्रश्नः भवति कथं पुनः इदम् उभयं लभ्यते? उच्यते लभ्यम् इत्यः। कथम्? इह तावत् वसन्ते ब्राह्मणः अग्निन् आदधीत्। तत्र अग्न्याधानं यज्ञमुख प्रतिपत्त्यर्थं भवति। तो सकृताधाय कृतः शास्त्रार्थः प्रतिपन्नं यज्ञमुखम् इति कृत्वा पुनः प्रवृत्तिर्न स्यात्। अतो अत्र अवयवेन शास्त्रार्थ सम्प्रत्ययः प्रतीयते। तथा गर्भाष्टमे ब्राह्मणः उपनेयः इति उपनयनं संस्कारार्थं सकृच्च असौ उपनीतः संस्कृतः भवति। अतः अत्रापि अवयवेन शास्त्रार्थः सम्प्रतीयते, अर्थात बारंबारं तत्कार्यं न क्रियते। तथा त्रिः हृदयंगम आभिः अदिभिः अशब्दाभिः उपस्पृशेत् इति वाक्यं वर्तते। आभिः अदिभिः अशब्दाभिः, अशब्दाभिः आभिः अदिभिः अर्थात मंत्र विनैव हृदयंगम त्रिः स्पृशेत्। हृदयंगम परत्रयं तत्र स्पृशेत् इत्यर्थः। तत्र उपस्पृशवो नाम किं नाम उपस्पर्शनम्। कथं क्रियते उपस्पर्शनम्? उच्यते उपस्पर्शनं शौचार्थम्। शौचार्थम् और पवित्रता विधानार्थम् इत्यर्थः। सकृच्चाशौ उपस्पृश्य शुचिर्भवति। एकवारं जलं स्पृष्ट्वा सः पवित्रः भवति। अतो अत्रापि अवयवेन शास्त्रार्थः सम्प्रतीयते। यह इदानीं ब्राह्मणा न हन्तव्या, सुरा न पेया, ब्राह्मण वधे सुरापाने च महान् दोषः उक्तः। स ब्राह्मण वध मात्रे सुरापान मात्रे च प्रसक्तः। केवल एकवारम् एकस्मिन् विषये नास्ति, अभी सम्पूर्णस्य समुदायस्य विषये तादृशः शब्दः प्रयुक्तः वर्तते। अतो अत्र अनवयवेन शास्त्रार्थः सम्प्रतीयते, अवयवेन शास्त्रार्थः न सम्प्रतीयते। तथा पूर्वयः ब्राह्मणः प्रत्युत्थया, पूर्वयः अर्थात पूर्वयः अर्थात अस्माकं पूर्ववर्तिनः ये आचार्याः सन्ति ते ब्राह्मणः पूर्वयः ब्राह्मणः यदा कश्चन आगच्छति तं प्रति उत्थेयः प्रत्युत्थेय इत्यर्थः। पूर्ववयसः अप्रत्युत्थाने दोषः उक्तः, अर्थात पूर्ववयसि समागते तद विषये अप्रत्युत्थानं यद् भवति तत्र दोषः दत्तः वर्तते। प्रत्युत्थाने च गुणः कथितः वर्तते। कथम्? ऊर्ध्वं प्राणा ह्युत्क्रामन्ति यूनस्थविर आयति प्रत्युत्थानाभिवादाभ्यां पुनस्तान् प्रतिपद्यते। अर्थात यदा कश्चन स्थविरः वृद्धः
ज्ञानवृद्धः वयोवृद्धः आचारवृद्धः समाजवृद्धः एवं भूतः कश्चन जनः आयाति तत्र तं दृष्ट्वा ये अस्माकं प्राणाः भवन्ति ते ऊर्ध्वम् उत्क्रामन्ति तर्हि तेषां पुनः स्वस्थाने स्थापनं कथं भवितुमर्हेत् तदा उच्यते प्रत्युत्थानाभिवादाभ्यां यदा वयं प्रत्युत्थानं कुर्मः अभिवादनं कुर्मः तेषां तदा ते प्राणाः पुनः प्रतिपद्यते पुनस्तान् प्रतिपद्यते इति क्रमेण तादृशं स्वरूपम् अत्र दत्तं वर्तते स च पूर्वयः मात्रे अत्र अयं कार्यविशेषः प्रसक्तः वर्तते अतो अत्रापि अनवयवेन शास्त्रः सम्प्रतीयते अवयवेन शास्त्रार्थः न सम्प्रतीयते तद् यथा ब्राह्मणो वसन्ते ब्राह्मणः अग्निष्टोमादिभिः कृतुभिः यजेत् इज्जायाः किञ्चित् प्रयोजनम् अत्र उक्तं वर्तते किं प्रयोजनं वर्तते इज्जायाः उच्यते स्वर्गे लोके अप्सरसः एनं जाया भूत्वा उपशेरते स्वर्गे लोके अप्सरसः स्वर्गे लोके अप्सरसः यदा स्वर्गलोके गच्छति सः जनः तदा अप्सरसः किं कुर्वन्ति एनं जाया भूत्वा उपशेरते एतस्य जनस्य स्वर्गगामिनः जाया भूत्वा तत्र पत्नी भूत्वा उपशेरते अर्थात् तेन सह शयनं कुरुते इत्यर्थः तच्च द्वितीयस्याश्च तृतीयस्याश्च इज्जायाः फलं भवितुमर्हति तच्च फलं द्वितीयस्य इज्जायाः भवितुमर्हति द्वितीयस्याः इज्जायाः तृतीयस्याश्च इज्जायाः फलं भवितुमर्हति अतो अत्रापि अनवयवेन शास्त्रः सम्प्रतीयते अवयवेन शास्त्रार्थः न सम्प्रतीयते तथा शब्दस्यापि ज्ञाने प्रयोजनमुक्तं वर्तते कीदृशं प्रयोजनमुक्तं वर्तते एकः शब्दः सम्यक् ज्ञातः शास्त्रान्वितः सुप्रयुक्तः स्वर्गे लोके च कामधुक् भवति एकः शब्दः यथा एकः शब्दः कथं भूतः शब्दः शास्त्रान्वितः अर्थात् व्याकरणादि शास्त्रे व्युत्पादनयुक्तः सुप्रयुक्तः अर्थात् यत्र तस्य शब्दस्य प्रयोगः विधेयः तत्र तेन रूपेण तस्य शब्दस्य प्रयोगः अस्माभिः कृतः भवेत् अतएव सः शब्दः सुप्रयुक्तः भवति स्वर्गे लोके च कामधुक् भवति स्वर्गे लोके कामधुक् भवति अर्थात् यद् यद् सः जनः इच्छति तत्तत्सर्वं सः लभते एवं रूपेण कामधुक् भवति किमर्थे द्वितीय तृतीयश्च प्रयुज्यते न वै कामानां तुष्टिरस्ति यतो हि द्वितीयः तृतीयः कथम् एका एव तत्र अप्सरा स्यात् द्वितीयायाः तृतीयायाः का आवश्यकता भवति उच्यते न वै कामानां तृप्तिरस्ति यतो हि कामानां तृप्तिः न भवितुमर्हति एवं रूपेण अत्र भूयान् विचारः अग्रेपि वर्तते समयाभावात् अत्र विरम्यते सर्वेभ्यो नमः जयतु भारतं जयतु संस्कृतम्।